नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं नाट्यशास्त्रस्य षष्ठाध्यायस्य एकादशभागस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। बिभत्सरसोत्पत्तौ कारणानि कानि कानि भवन्ति। अवांछितदर्शनं गन्धः रसः स्पर्शः शब्ददोषात् उद्वेगजनितभावात् बिभत्सरसः उत्पद्यते। एतानि एव बिभत्सरसोत्पत्तौ कारणानि भवन्ति। बिभत्सरसः कैः अभिनीयते अथवा बिभत्सरसः कथं समनोद्भवति। मूखनेत्रयोः विघूर्णनेन नासानेत्रयोः आच्छादनेन मुखावनतकरणेन अव्यक्तपादपतनादिभिः बिभत्सरसः अभिनीयते। यथा अनभिमतदर्शनेन च गन्धरसस्पर्शशब्ददोषैश्च उद्वेजनैश्च बहुभिर्बिभत्सरसः समुद्भवति। अद्भुतरसस्य स्थायी भावः कः? विस्मयः। विस्मयः कस्य रसस्य स्थायी भावः भवति? अद्भुतरसस्य। अद्भुतरसः केभ्यः विभावेभ्यः उत्पद्यते? दिव्यवस्तुदर्शनात् ईप्सितमनोरथपूरणात् उत्तमवचनात् देवालयात् सभागृहात् विमानात् असंभावित मायायाः इंद्रजालदर्शनात् एतेभ्यः सर्वेभ्यः विभावेभ्यः अद्भुतरसोत्पत्तिर्जायते। अद्भुतरसस्य अनुभावाः के भवन्ति? नयनविस्तारः निमेषप्रेक्षणं रोमाञ्चः अश्रु स्वेदः हर्षः साधुवादप्रदानम् अत्युच्चशब्दैः हाहाकारकरणं हस्तपाद अङ्गुल्यादीनां चालनम् एतैः सर्वैः अनुभावैः अद्भुतरसः एव जायते। अद्भुतरसस्य के अनुभावैः अभिनयाः करणीयाः। नयनविस्तारः निमेषप्रेक्षणं रोमाञ्चः अश्रु स्वेद हर्ष साधुवादप्रदानम् अत्युच्चशब्दैः हाहाकारकरणं हस्तपाद अङ्गुल्यादीनां चालनम् एतैः सर्वैः अनुभावैः अभिनयाः प्रयोक्तव्याः। अद्भुतरसस्य व्यभिचारी भावाः के भवन्ति? स्तम्भः अश्रु स्वेद गद्गदः रोमाञ्चः आवेगाः संभ्रमाः प्रदर्शनं जडता उन्मादः धृतिः प्रलयः इत्यादयः व्यभिचारिणः भवन्ति। के अद्भुतरसस्य विभावरूपाः विज्ञेयाः भवन्ति। अतिशयार्थयुक्तवाक्यं शिल्पं कर्म रूपं एते अपि अद्भुतरसस्य विभावाः भवन्ति इति विज्ञातव्याः।
यथा यत्त्वलति सय्यार्थयुक्तं वाक्यं शिल्पं च कर्म रूपं वा तत्सर्वमद्भूतरसे विभावरूपं हि विज्ञेयम्। अद्भुतरसस्य अभिनयः कैः जायते। हसः हाहाकार शब्दः साधुवादः बेपथुः गद्गदवचनं स्वेदादिभिः अभिनयः जायते। यथा स्पर्शग्रहोल्लूकशनैर्हाहाकारैश्च साधुवादैश्च बेपथुर्गद्गदवचनैः स्वेदाद्यैरभिनयस्तस्य। शृंगाररसस्य कति भेदाः सन्ति ते के। शृंगाररसस्य त्रयः भेदाः सन्ति। यथा वाङ्शृङ्गारः वाचिकशृङ्गारः नेपथ्यशृङ्गारः वस्त्रशृङ्गारः क्रियाशृङ्गारः कार्यशृङ्गारः इति। यथा शृङ्गारं त्रिविधं विद्यात् वाङ्नेपथ्यक्रियात्मकम्। अद्य एतावत्पर्यन्तम् एकादश भागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः द्वादश भागस्य विषये आलोचनां विधास्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।